कर्मयोगः अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरेण नियोजयसि केशव व्यामिश्रेण भवाक्येन बुद्धिर्मयायसि मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्यं। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्येन कर्मयोगेन योगिनां न कर्मणामनारम्भः नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समाधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते यवसः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य योऽस्ते मनसा स्मरन् इन्द्रियार्थाभिमूढात्मा मिथ्याचारः च उच्यते यस्त्रिन्द्रियाणि मनसा नियम्य रमते अर्जुन कर्मेन्द्रियाणि संयम्य योऽस्ते मनसा स्मरन् इन्द्रियार्थाभिमूढात्मा मिथ्याचारः च उच्यते यस्मिन्द्रियाणि मनसा नियम्य रमते अर्जुन कर्मेन्द्रियाणि कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायाय कर्मणा शरीरयात्राभिसोते न प्रसिद्धेन कर्मणा। ॐ तस्यादिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरि